स्ः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदया स्वाहा ॐ भूर्भुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदया स्वाहा इदं सवित्रेदं न ममः స్వస్తి వాచన మంత్రాలతో ఔతిష్టము ఓ అగ్నిమీళే పురోహితం యజ్ఞ దృత్విజం హోతరం రత్నం స్వాహితే వూనభే అగ్ని సుగాయనోభ స్వాన స్వస్త స్వా ॐ स्वस्ति नोमितामश्विना भगः स्वस्ति देव्यधिरनर्वणः स्वस्ति भूषा सुरोदधातुनः स्वस्ति द्यावापृथिवी सुचेतुना स्वाहा ॐ स्वस्तये वायुमुखप्रभामहे सोमं स्वस्ति भुवनस्य यस्पतिः बृहस्पतिं सर्वगणं स्वस्तये स्वस्तय दीत्या भवन्तु नः स्वा ॐ विश्वे देवानो वध्या स्वस्तये वैश्वानरो वसुरग्नि स्वस्तये देवा अवन्तु भव स्वस्तये स्वस्ति नो रुद्रा पा त्वं हसः स्वाहा ॐ स्वस्ति मित्रा वरुणा स्वस्ति मध्ये रेवती स्वस्ति न इन्द्रश्चाग्निश्चा स्वस्ति नोऽ कृधे ॐ स्वस्ति बन्धा मरुचरेमा सूर्या चन्द्रमसा विभा पुनर्दधता गदा जानता सङ्गमे महे स्वाहा ओम ये देवानाम ये जिया ये जियानाम अनोर ये जत्रा मृतार दज्जाह तेनोरा संता मुरुगाय मध्य युयम सदानह स्वाहा ओम ये भ्यो माता मधुमत्तिन वदे बयाह भी उक्खशुष्मान् वृषभरान् स्वप्नसस्तामादित्यामनुमदा स्वस्तये ॐ नृचक्षसो निमिषन्तो अर्हणा बृहदेवासोऽमृतत्वमानशुः ज्योतिरधा अनागसो दिवो वर्ष्माणं वसते स्वस्तये स्वाहा ओ साम्राजो ये सुहृधो यजमाययोरपरिहृता दधिरेधिविक्षयम् तामाविवासनमसा सुवृत्तिभिर्महो आदित्यामदितिं स्वस्तये ॐ को वा सोमं राधतियं जुचोषथा विश्वे देवासो य यतिष्ठन को वोध्वरं तु विजाता अरङ्करद्यो न न स्वस्तये ॐ येभ्यो होत्राम्रध मामाये जे मनुः समिधाग्निर्मनसा सप्तो द्रुभिधा अभयं शर्म यच्छता सुगानाकर्तसुपधा स्वस्तये यै शिरे भुवनस्य प्रजेतसो विश्वस्य स्थातुर्जगतश्च मन्तवः तेनाकृतादकृतादेन स स्वर्यद्या देवास पिभृता स्वस्तये स्वाहा ॐ भरेष्मम् हवामहे ॐहोमुचं सकृतम् दैव्यं जनम् अग्निम् मित्रम् वरुणम् सातये भगम् द्यावापृथिवीमरुता स्वस्तये स्वाहा ॐ सुत्रामाणम् पृथिवीं द्यामनेहसं सुशर्माणमधितिं स्वप्रणीतिं दैवीं नाभं स्वरित्रामनाकसामस्रवन्ती मारुहेम मा स्वस्तये स्वाहा ओम विषय तत्राधि वो च दोतय राय धन्नो दुरे वाया बिहृतः सत्य आवो देव औत्या होवे मा श्रुन्वतो अवसे स्वस्तये ओम मपमी वा आरे देवा देशो अस्मद्युयोतनो रुणः शर्म यच्छता स्वस्तये स्वाहा ॐ मरिष्टसमतो विश्वयेधते प्रजाभिर्जायते धर्मण स्वरि यमादित्यासो न यथा सुनीतिभिरति विश्वानि दुरिता स्वस्तये ॐ यं देवासो वधवाजसादौ यं शोरसादामरुतो धने रादर्यावाणं रथमिन्द्र नसी स्वस्तये स्वाहा ॐ स्वस्तिनावध्यासुधन्वसु स्वस्त्यप्सु वृजने स्वर्वति स्वस्ति न पुत्रकृधेषु योनिषु स्वस्ति राये मरुतो दधातन ॐ स्वस्तिरिद्धि प्रपथे श्रेष्ठा रिक्नस्वत्यभिया वा ममेति सानो अमासो वर्णे निपातु स्वावेशा भवतु देवगोपा स्वाहा शे धोर्जे द्वाय वस्थ देवो वह सविता व्रत्म दुश्रेष्ठमाय कर्मण आव्यायम घाइन्द्रा भाग प्रजीरनमीवा अयक्मा मावस्ते नैशता मसोधुआस्ोपत सैत बीजम से पशूंबाही स्वाह ओ मानो भद्रा हृत हो यदो दासो दास उद देवानो यथा सदमिद्वृधे असन्नप्रायुवो रक्षितारो दिवे दिवे स्वाहा ॐ देवानाम् भद्रासुमतिर्रुजोयताम् देवानाम् रातिरभिनो निवर्तताम् देवानाम् सख्यमुपसेदिमा वयम् प्रतिरन्तु जीवसे स्वाहा ॐ तमीशानं जगतस्तस्थुषस्पतिं धियं जिन्वमवसे होमहे वय उषानो यथा वेदसामसद्वृधे रक्षिता वायुरदत्तः स्वस्तये स्वाहा ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्वभेदाः स्वस्ति नस्ताक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ भद्रम् कर्णेभिः शृणुयाम देवाः भद्रम् पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गै तुष्ट्वा सस्तनोभिर्यशेमहि देवहितं यदायुः स्वाहा ॐ अग्न आयाहि वीतये गृणानो हव्यदातये निहोता ससि बर्हिषि स्वाहा ॐ त्वमग्ने यज्ञानां होता विश्वेषां हितः देव जने स्वाहा ओम ये दृषप्ताह पर्यंदी विश्वरूपाणि विब्रतह वाचस्म दीर्घलादेशाम तन्वोद्यद धातुमे स्वाहा इति स्वास्ति